सर्वेभ्यो नमो नमः। मम नाम पूजिता। अहं राजीवगान्धीपरिसरे शिक्षाशास्त्री द्वितीयवर्षं पठन्ती अस्मि। अद्य वयं नीतिशतके पञ्चमश्लोकं पठामः। लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासाधयेत् न तु प्रतिनिविष्टमूर्खजनचित्तमाराधयेत्। लभेत सिकतासु तैलमपि यत्नतः पीडयन् पिबेच्च मृगतृष्णिकासु सलिलं पिपासार्दितः कदाचिदपि पर्यटन् शशविषाणमासाधयेत् न तु ప్రతినివిష్టమూర్ఖజనచిత్తమారాధయేత్। అర్థాత్ ఒకవేళ పట్టుదలతో ప్రయత్నిస్తే ఇసుక నుంచి కూడా నూనెను వెలికి తీయవచ్చు. కొందరైతే మాయానీటి రూపం నుంచి కూడా నీళ్లు తాగగలుగుతారు. ఒక్కోసారి తిరుగుతూ ఉన్న కుందేలుకు కూడా కొమ్ములు కనిపించవచ్చు. కానీ హఠగ్రాసమైన మూర్ఖుడి మనసు ప్రసన్నత చెందడం మాత్రం ఎప్పటికీ ఎలాగైనను సాధ్యపడదు.